श्रीः श्रीमते रामानुजाय नमः श्रीमते निगमान्तमगादेशिकाय नमः श्रीमद्भागवते दशमस्कन्दे श्रीरुक्मिणीस्तवनं श्रीरङ्गरामानुजमहादेशिकाय नमः श्रीरुक्मिण्युवाच नन्वेव मे तदरविन्दविलोचनाघ यद् वै भवान् भगवतो सदृशी विभुं नखा क्व स्वेमहिन्यरतो भगवां स्त्रियति सखा क्वाघम् गुणप्रकृतिरज्ञ गृहीतपादा सत्यं वयादिवगुण्य गुरुक्रमान्तघा समुद्र समुद्रभुबलम्बनमात्र आत्मा नित्यं गदिन्द्रियगणैः कृतविग्रहस्त्वं त्वत्सेवगैरनृपपदं विदुतं तमान्तं त्वत्पादपद्मकरन्दजुषां मुनीनां वत्मास्फुडं नृपसुभिर्ननु दुर्विभाव्यम् यस्मादलौकिकमिवेहि तमेश्वरस्य उमं स्तवेहि दमतो अनुयेभमन्तम् निष्किञ्जनो ननु न यदोऽस्ति किञ्चित् यस्मै बलिं बलिभुजो विहरन्त्यजात्यागा न त्वा विदन्त्य सुतृपोन्दगमाट्य दान्तागा पृष्टो भवान् बलिभुजामभिधिं त्वं वै समस्त पुरुषात्मयफलात्मा यद्वाञ्जया सुमतयो विसृजन्दिकृष्णं देषां विभो समुचितो भवद समाजघा पुंसस्त्रिया चरदयो सुगदुग्गिनोर्न त्वं यस्त दण्डमुनिभिर्गदिदानुभव आत्मा आत्मदश्च जगदामिधि मे भृतोऽसि हित्वा भवत्प्रभवुदीरितकालवेगतवस्तासि शो ज नागपदीन् कुदोन्ये चट्यम्बसस्तव गदाग्रज यस्तु भूपान् वित्राव्यसार्गनिनदेन जहर्कद मां त्वं सिंहो यदा स्वपलिमीश वसून् स्वभागं देव्योभयात् यदुततिं जरणं प्रबन्नघा यञ्जयान्नृपसि कामन योऽगमैन्य जायन् तनाघुष दयादय ऐक्यभत्यं राज्यं विसृज्य विविसुर्वनमम्बुजक्ष सीदन्ति तेनुपदवीं दयिहास्तिता किं गान्यं श्रये तदवपादसरो जगन्तम् आक्राय सन्मुगरितं जनतापवर्गम् लक्ष्म्यालयं त्वविगणय्य गुणालयस्य मत्या सदोरुपयमर्थविक्तसृष्टिः तं त्वानुरूपमभजं जगदामदिसम् आत्मानमत्र च भरत् च कामपूरं स्यान्मे दवाङ्रणं श्रुतिभिप्रमन्त्या यो वै भजन्तमुभयाद्यन् ऋता भवर्गः तस्याुदनृपा भवदोपदिष्टाः स्त्रीणां गृहेषु करकोष्वबिडालप्रत्याग यत्कर्णमूलमरिकर्षन् नो भयात् युष्मत्कदा मृड विरिञ्जसभा सुम श्रुरोम नगके विनत्तमन्दघा मां सास्ति रक्तकृमि वित्तवादं जीवच्छवं भजति गान्धमदिर्विमूढा या ते पदाब्जमगरन्द स्त्री अस्त्वं भुजाक्षममदि चरणानुरग आत्मन्द्रदस्य मयि जानीरिक्तृष्टिः यर्ह्यस्य वृद्धयवभातर ज्योतिमात्रो मामीक्षसे त्वदुघ न परमानुगम्ब इति श्री रुक्मिणीस्तवनं समाप्तं सर्वं श्रीकृष्णार्पणमस्तु अडियेन् रामानुजदासन् लोका समस्ता सुखिनो भवन्तु सर्वे जना सुखिनो भवन्तु